अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां दशमस्कन्धे अष्टोत्रिंशोऽध्याय प्रारंभ। शिशुकुवाच अक्रूरो यपि च त्वां रात्रिं मधुपुर्यां महामतिहि उषित्वा रथमस्तायो प्रजजो नन्दगोकुलं गच्छन् पथि महाभागो भगवती अम्बुजे क्षणे भक्तिं परां मदगतो एवं एतद् अचिन्तयत् किं मया चरितं भद्रं किं तप्तं परमं तपः किं वाथापि अर्हते दत्तं यद्रक्षामि अद्य केशवं ममैतद्दुर्लभं मन्नो उत्तमश्लोकदर्शनं विषयात्मनो यथा ब्रह्मकीर्तनं शूद्रजनमनः मैवं ममाधमस्वापि स्वाद्देवाच्युतदर्शनं ह्रियमानः कालनद्या कश्चित्तरति कश्चन मम आद्यमङ्गलं नष्टं फलोवांश्चैव मे भवः जन्नमस्ये भगवतो योगी ध्यायांघ्री पंकजं कंसो बताद्याकृतौ मे अत्यनुग्रहं द्रक्षे अंघ्रिपद्मं प्रहीतो अमुना हरिः कृतावतारस्य दुरत्वयं ममः पूर्वे अतरञ्जन् जन्नखमण्डलोत्तिषा कंसो वताद्दाकृतो मे अत्वानुग्रहं द्रक्षे अङ्घ्रिपद्मं प्रहितो अमुना हरिः कृतावतारस्य दुरत्वयं तमः पूर्वे अतरञ्जन्नखमण्डलोत्तिषा यदर्चितं ब्रह्म भवादिभिः सुरैः यदर्चितं ब्रह्म भवादिभिः सुरैः श्रिया च दिव्या मुनिभिः सशात्वतैः गोचारनयानुचरैश्चरद्वने यद्गोपिकानां कुचकुमकुमाङ्कितं द्रक्ष्यामि नूनं सुकुपोलनासिकं स्मितावलोकारुणकञ्जलोचनम् मुखं मुकुन्दस्य गुरालोकावृतं प्रदक्षिणं मे प्रचरन्ति वै मृगाः अपि अद्यो विष्णोर्मनूयत्वं पीयूषो भारावतारायो भुवो निजच्छया लावन्नधम्नो भवितोपलम्बनं मह्यं न सात् फलमञ्जसादृश य इक्षिता अंहोरहितो अपि अशत्सतुः स्वतेयसा पास्तोत्तमोभिराभ्रमः स्वमायात्मनोरचितैः तदीक्षया प्राणाख्यधीभिः सदनेषु अभीयते यः इक्षता अंहोरहितो योऽपि अशत्सतुः स्वतेयसा पास्तोत्तमोभिधाभ्रमः समाययात्मनोरचितैः तदीक्षया प्राणक्षधीभिः सदनेषु अभीयते यस्याखिलामि बहवि जस्याखिलामि बहवि सुमङ्गलैर्वाचो विमिश्रा गुणकर्मजन्मभि प्राणन्ति शुम्भन्ति पुनन्ति वै जगत् यास्तद्विरक्ता शवशोभनामतः स चावतीर्ण किलो सत्त्वतान्वयि ससेतु पालाम् अमरवर्जो शर्मकृत् यशो वितन्वनो व्रजो आस्तु ईश्वरो गायन्ति देवा जदशेषमङ्गलं
तम तु अद्दो नूनम महताम गतिम गुरुम त्रिलोक्यांतम दृशीमत महोत्सवम रूपम दधानम श्रियो ईप्सितास्पदम द्रक्षे ममासन उषसो सुदर्शनः अथा वरुणो सपदीशयो रथात् प्रधानपुंसोश्चरणं सलब्धये अथा वरुणो सपदीशयो रथात् प्रधानपुंसोश्चरणं सलब्धये धिया धृतं जोगिभिरोऽपि अहं ध्रुवं नमस्यो आभ्यांचो सखी न ब्रजौकसः अपि अंग्रिमूले पतितस्व मे विभु अपि अंग्रिमूले पतितस्व मे विभु शिरसि आधास्यत् निजो हस्तपंकजम् अपि अंग्रिमूले पतितस्व मे विभु अपि अंग्रिमूले पतितस्व मे विभु शिरसि आधास्यत् निजो हस्तपंकजम् दत्ताभयं कालो भुजंगरंहसा प्रोद्देजितानां शरणैषिणां नृणां समर्हनं यत्र निधायो कौशिकः स्तथा बलिश्चापो जगत्त्रयेन्द्रतां समर्हनं यत्र निधायो कौशिकः स्तथा बलिश्चापो जगत्त्रयेन्द्रतां समर्हनं यत्र निधायो कौशिकः स्तथा बलिश्चापो जगत्त्रयेन्द्रतां जद्वा विहारे ब्रजजोषितां श्रमं स्पर्शेण सौगन्धिकगन्धी अपानुदत् समर्हनं यत्र निधायो कौशिकः स्तथा बलिश्चापो जगत्त्रयेन्द्रतां यद्वा विहारे ब्रजजोषितां श्रमं स्पर्शेन सौगन्धिको गन्धी अपानुदत् न मयि उपश्वति न मयि उपश्वति अरिबुद्धिमच्युतः न मयि उपैष्वति न मयि उपैष न मयि उपैष्वति अरिबुद्धिमच्युतः कंसस्य दूतः प्रहितो विश्वदिक् यो अन्तर्बहिश्चेतस एतदिहितं क्षेत्रज्ञो ईक्षति अमलेन चक्षुषा अपि अङ्घ्रिमूले अवहितं कृताञ्जलिं मामीक्षता सस्मितम् आदयादृशा ओपि अङ्घ्रिमूले अवहितं कृताञ्जलिं ममीक्षिता सस्मिता सस्मितमाद्रयादृशा ओपि अङ्घ्रिमूले अवहितं कृताञ्जलिं मामीक्षिता सस्मिताद्रयादृशा ओपि अङ्घ्रिमूले अवहितं कृताञ्जलिं मामीक्षिता सस्मितमाद्रयादृशा सपदि अपद्धस्तो समस्त किल विशो बोढामुदं वितो विशङ्को ऊर्जितां सुहृत्तमं ज्ञातिमनन्नदैवतं दोर्भ्यां बृहद्भ्यां परीरप्सि अते अथो मां ओपि अङ्घ्रिमूले अवहितां कृताञ्जलिम् मामीक्षता सस्मिताद्रयादृशा सपदि अपधस्तु समस्त किल विशो बोढा मूदं वितविशङ्क्य ऊर्जितां ओपि अङ्घ्रिमूले अवहितां कृताञ्जलिं मामीक्षता सस्मिताद्रयादृशा सपदि अपधस्तु समस्त किल विशो बोढामुदं वितो विशङ्क्य ऊर्जितं सुहृत्तमं ज्ञातिमनन्नदैवतं
दोभ्याम बृहद्भ्याम परीरप्सति अथोमाम आत्मा ही तीर्थी क्रियते तदैव मे बंधस्यो कर्मात्मको उच्छसति अतः उच्छसित ततः सुहितमं ज्ञाति मनन्नो दैवतम दोभ्याम बृहद्भ्याम परीरप्सति अथोमाम आत्मा ही तीर्थी क्रियते तदैव मे बंधस्यो कर्मात्मको उच्छसित ततः सुहितमं ज्ञाति मनन्न दैवतम दोभ्याम बृहद्भ्याम परीरप्सति अथोमाम आत्मा ही तीर्थी क्रियते तदैव मे बंधस्य कर्मात्मको उच्छसति उच्छसीति अतः सुहितमं ज्ञाति ममन्नो दैवतम द्रोभ्याम बृहद्भ्याम परीरप्सति अथोमाम आत्मा ही तीर्थी क्रियते तदैव मे बंधस्य कर्मात्मको उच्छसित ततो लब्धांग संगम प्रणतम कृतांजलिं मां वक्षति अक्रूरो ततेति उरुस्रवा तदा वयम् जन्मो भृतो महीयसा नैवाद्रितो यो धिग् अमुस्य जन्म तत् लब्धांग संज्ञम प्रणतम कृतांजलिं मां वक्षति अक्रूरो ततेति उरुस्रवः तदा वयम् जन्म भृतो महीयसा नैवाद्रितो यो धिग् अमुस्य जन्म तत् न तस्सो कश्चिद्दहितो सुहृत्तमो न चाप्रियो देश्य उपेक्ष एव वा न तस्य कश्चिद्दयितो सुहृत्तमो न चाप्रियो देश्य उपेक्ष एव वा तथापि भक्तानो भजते यथा तथा सुरद्रुमजद्वद् उपाश्रित अर्थदः किञ्चाग्रतो मा अवनतं यदुत्तमः स्मयन् परीष्वज्जो गृहीतम् अञ्जलौ गृहं प्रवेश्वाप्तु समस्तो सत्कृतं सम्प्रक्षति कंसकृतं सबन्धुषु शिशुकुवाचो इति संचिन्तयन् कृष्णं सफलगुत्तनयो अध्वनि रथेन गोकुलं प्राप्तो सूर्यश्चास्तो गिरिं निप पदानि तस्याखिलोकपालो किरीटजुष्टामलपादरेण पदानि तस्याखिलोकपालो किरीटजुष्टामलपादरेण ददर्श गोष्ठे खितिकौतुकानि विलक्षितानि अब्जोज्जवाङ्कुशाद्वै ददर्श तद्दर्शनाह्लादो बिभृद्ध संभ्रमः प्रेम्णोर्धो रोमाश्रुकलाकुलेक्षणः रथादवस्कन्दो शतेषु अचेष्टतो प्रभुरमोनि अङ्घ्रिरजांसि अहुइति देहं भृतामि यानर्थो हित्वा दम्बं भियं शुचं सन्देशाद्जो हरेर्लिङ्गदर्शनो श्रवणादिभिः ददर्श कृष्णं रामं च व्रजे गोदोहनं गतो पीतो नीलाम्बरोद्धरो शरदम्बूरुहेक्षणौ किशोरौ श्यामलौ श्वेतौ श्रीनिकेतौ बृहद्भुजौ सुमुखौ सुन्दरो वरौ बालोद्दिरदविक्रमौ ध्वजो वज्राङ्कुशान्तजै श्चिन्नी त्वयि रङ्ग्रिभिर्व्रजम्
Sovayanto Mahatmano Sano Krosho Smitekshano Udaru Udaru Ruchirokrido Udaru Ruchirokrido Sagbino Banomalino Udaru Ruchirokrido Sagbino Banomalino Punyo Gandhanu Liptango Snato Birajo Vasaso Pradhana Purusho Addo Pradhana Purusho Addo Jagad Hetu Jagad Pati Avatirno Jagati Arthi Sangseno Balokeshabo Disho Bitimira Rajan Kurvano Pravayasaya Yatha Markataha Shailo Ropascho Kanakas Chito Rathaturnam Abapluto Shokrudohos Nehuvihala Papato Charano Pante Dandabad Rama Krishna Yoho Bhagavad Darshanallah Dubaspo Paryakchulekshana Pulaka Chitango Oth Kanchat Swakshane Nasakanat Nripo Bhagavan stam abhipretto ratang yankita panina parireve abhupakrishto kisho pitoho pranato vasala Bhagavan stam abhipretto ratang yankita panina parireve abhupakrishto pitoho pranato vasala Shankarsanascho pranatum pukviho mahamana grihitva panina panim anayot sanujo griham Prishtvatho svagatam tasmai niveddo cha varasanam prakshallo vidibhat padu madhu parkarhanam aharat niveddo ganchati thai Sambhaiho sranto madritaha Anyam bahugunam medhyam Shraddhayopaharad vibuhu Tasmai bhukto bhate pritva Ramaha paramo dharmavit Mukho vasair gandhamallai param pritim vedhat punaha Prapaccho satkritam nandaho katham sa nirano gruhe Kangse jivoti dasharho saunapala ivabayoho Jo avadhit sashvashuto stokano Krasantas asutri pakhalaha Kingno shittat prajanam bhakushalam bimishamahe Jo avadhit Shashvashustokano Kroshunta Asutripakhalaha Kingnushit Tatprajanamba Kushalam Vimishvamahi Itvam Sunritaya Vacha Nandena Susavajita Okrudaha Paripristena Yahu Adho Parisramam Iti Simad Bhagavaji Mahapurana Paramahansa Sanghitayam Bhaiya Sikcham Dasame Skandi Simad Akrudagamanam Namo Astotrinksho Dhyoho Samaptaha Atho Simad Bhagavaji Mahapurana Paramahansa Sanghitayam Bhaiya Sikcham Dasame Skandi Ekonas Chattarinksho Dhyoho Prarambaha Sisukubacho Shukopavishtaha Paryanke Ramakrishno Urumanitaha Lebhe Manoratana Saravana Pati Jano Sachakaraha Kim Alabhyam Bhagavati Prasanne Siniketani Tathapi Tatpararajanna Hi Banchanti Kinchano Sayantanasanam Kritva Bhagavan Devakishutaha Srihitsu Vrittvam Kaṃsasya Prapaccha Anyas Chikirshitam Sri Bhagavan Vacho Tato Shomagataha Sri Bhagavan Vacho
तातो सौम्यागतः कश्चिद् स्वागतं भद्रमस्तुवः उपीशो उपीश्व जाति बंधूनां अनमेव मनामयम् किंनु न कुशलं पृच्छे एधमाने कुलामये कंसे मातुलनाम अंगो शानम नस्तत् प्रजा सूच अहो अस्मद् भूरि पित्रो अहो अस्मद् अभूत भूरि अहो अस्मद् अभूत भूरि पित्रोर विजुनो मार्जयो अहो अस्मद् अभूत भूरि पित्रोर विजुनम आर्जयो जदहेतोः पुत्रो मरणम जदहेतोर बंधनम तयोः दिष्टाद्दो दर्शनम सानम मह्यं व सौम्यकांक्षितम संजातम वर्णतां तातो तवागमन कारणम शिशुकुवाजो पृष्ठो भगवता सर्वं वर्णयामासु माधव वैरानुवंध्यं जदुषु वसुदेवो वधोत्तमं यत्सन्देशो यदर्थं वा दूतः संप्रेषितः स्वयं जदुक्तं नारदेन अस्यो सज्जन्मनानोकदुन्दुभिः श्रुत्या क्रूरवचः कृष्णो बलश्च परवीरः प्रहर्षनन्दं पितरं राज्ञा दिष्टं विजोग्यतुः गोपानो समादिशत्सो ओपि गृह्यतां सर्वगोरसं गोरसः गोपानो समादिशत्सो ओपि गृह्यतां सर्वगोरसः उपायनानि गृह्णीध्वं युज्यन्त्यां सकटानि च जास्यामः शो मधुपुरीं दास्यामो नृपतिरसान् द्रक्ष्यामः सुमहत्पर्वो यान्ति जानुपदः किल एवम् आघोषयत्खत्रा नन्दो गोपो स गोकुले आघोषयत् खत्यानन्दो गोपो स्वगोकुले गोपोस्तास्तदुपसृतो बभूवुर्व्यथिता भृशं रामकृष्णो पुरुं पुरीं नेतुम् अक्रूरं व्रजमागतं कश्चित्तत्कृतो हृत्वापो सासो म्लानो मुखश्रियः संस्रादुकुलबलयो केशो ग्रंथश्च काश्चनो नान्यश्च तदुध्यानो निवृताशेषो वृत्तयोः नाभोजानन इमं लोकम् आत्मलोकम् गता इव स्मरन्तीश्चापरा सौरेरनुरागुस्मितेरिता हृदि स्पृशोश्चित्रो पदा गिरः संमुहुः स्त्रियः गोतिं सुलोलितां चेष्टां स्निग्धोहासावलोकनं शोकापहानि नरमानि प्रोद्दामचरितानि च चिन्तयन्तो मुकुन्दस्य भीता विरह कातरः समेतः सङ्गश प्रचुरश्रुमुखोच्युताशयः श्रीगोपोचु अहो विधातस्तवो न कश्चिद्दया संयोज्यो मैत्रा प्रणयेन देहिनः तांश्चाकृतार्थानो विजुन्यक्षी अपार्थोकं विक्रीडं ते अर्भकचेष्टितं यथा यस्त्वं पदश्वासी कुन्तलावृतं मुकुन्दभक्तं सुकोपलम् उन्नसं
शोकापनोदो स्मितलेशु सुंदरम करोषि परक्षम असाधुते कृतम क्रूरहस्तम अक्रूरसमक्षायास्मान क्रूरहस्तम अक्रूरसमक्षायास्मान चक्षुर्हि दत्तम हरसे बताज्ञवत् जेनैक देशे अखिल सर्गो सौष्ठवम् त्वदीयम् अद्राक्ष्मो वयम् मधुद्दिशः नानन्दो शूनो क्षणभङ्गो सौहृदः समीक्षते न सकृतातुरावतो विहारो गेहानो सज्जनान् सुतानो पतिं स्तद्दाशो मध्योपो गतानवप्रियः नानन्दसूनो क्षणभङ्गो सौहृदः समीक्षते न स्वकृतातुरावतु विहायो गेहानो स्वज्वनानो सुतानपतिं तद्दशं मध्योपगता नवप्रियः सुखं प्रभाता जननीरयमाशिषः सत्याबभूवो पुरयोषितां ध्रुवं यः संप्रविष्टस्यो मुखं वजस्पति पाश्यन्ति अपांगो उत्कलितो स्मितासवं तासां मुकुन्दो मधुमञ्जुभासित्वैर् गृहीतचित्तो परवानो मनस्यपि कथं पुनर्न प्रतियास्यति अवला ग्रामः सलज्जस्मितो विभ्रमैर्भ्रमन् अद्यो ध्रुवं तत्रोद्रीशो भविष्यति दशार्हो दशार्हो भूयान्धको वृषीशत्वताम् अद्यो ध्रुवं तत्रोद्रीशो भविष्यति दशार्हो भूयान्धको वृषीशत्वताम् महोत्सवः श्रीरमणं गुणास्पदं द्रक्षन्ति ये चाध्वनि देवकीश्रुतं मैतद्विधस्वाकुरुणस्यो नामभूद् अक्रूर इति एतद् अतीवो दारुणः सो असौ अनाश्वस्यो शोषौ वनाशस्यो सुदुःखितं जनं प्रियात् प्रियं नेष्यति पारमधन अनार्द्रोधीरेशो समास्थितरथं अनार्दोधीरेशो समाहितो रथं तम अन्नमि च तरयन्ति दुर्मदः अनार्दोधीरेशो समास्थितो रथं तम अन्नमि च तरयन्ति दुर्मदः गोपा अनोभि स्थविरैरुपेक्षितं दैवंचो नो अद्दो प्रतिकूलमिहति निवारयामः समुपेत्वमाधवं किं नो करिष्वनो कुलवृद्धो बान्धवः मुकुन्द संज्ञाद् निमिषार्धो दुस्तायान् दैवेन विध्वंसितोद्दीनचेतसां निवारयामः समुपेत्वमाधवं किं न करिष्वन् कुलभृद्वबान्धवः मुकुन्दसंज्ञाद् निमिषार्धोद्दुस्तायात् दैवेन विध्वंसितोदीनचेतसां यस्यानुरागललितोस्मितवल्गुमन्त्रो लीलावलोकपरिरम्भनरासगोष्ठां नीतः स्म न क्षणमिव क्षणदा विनातं गोपो कथं नु अतितरिमो तमो दुरन्तम्
जो अन्यः क्षये ब्रजम् अनन्तसक्षः परीतो गोपैर्भिषोन खुररजस्फुरिता लोकस्रक् जो अहन्यः क्षये ब्रजम् अनन्तसक्षः परीतो गोपैर्भिषोन खुररजस्फुरिता लोकस्रक् बेनम कन्नन स्मितो कटाक्षो निरीक्षणेन चित्यं खिनोति अमृतेनु कथं भवेम। श्री सुकवाच एवं ब्रुवाना विरहातुरा भृशं भजस्त्रियः कृष्ण विषक्तमानसः विसृज्य लज्जां रुरुदुः स्म सुस्वरं गोविंदो दामोदरमाधवेति स्त्रीनाम एवं रुदंतीनाम उदिते शवितर्यथ स्त्रीनाम एवं रुदंतीनाम उदिते शवितर्यथ वितर्यथ उक्रूरश्च दयामासो कृतो मैत्रादिको रथम गोपहास्तम मन्न सज्जन्त नन्दाद्यहा सकटिस्ततः गोपहास्तम मन्न सज्जन्त नन्दाद्यहा सकटिस्ततः अदायो उपायनम भूरि कुंभानो गुरसो संभृतानो गोपश्च दयितं कृष्णं मनोब्रजा ब्रज्जानो रंजितः गोपोश्च दयितं कृष्णं मनोब्रजानुरंजितः प्रत्यादेशं भगवतो क्यांखन्तिश्चावत स्थिरे तास्तथा तपतिर्भिक्षो सप्रस्थाने जदुत्तमः तास्तथा तपतिर्भिक्षो सप्रस्थाने जदुत्तमः संतयामासो सप्रेमै रायासो इति दोत्तकोई तास्तथा तपतिर्भिक्षो स्वप्रस्थाने जदुत्तमः संतयामासो सप्रेमैर् वायासो इति दोत्तकोई तास्तथा तपतिर्भिक्षो स्वप्रस्थाने यदुत्तमः शान्तयामासो स्वप्रेमै रायासो इति दोक्तकोई यावदलक्षति केतुर्यावत् द्रेणुरथस्य च अनुप्रस्थापित आत्मनो लेख्यानिव उपलक्षिता ता निराशा निबभृतुर्गोविंदो विनिवर्तने विशोका अहनी निन्योर गायन्तो प्रियचेष्टितं भगवानोपि संप्राप्तो रामक्रूरो युतो निप रथेन वायुवेगेन कालिंदीम अघनासिनीम तत्रोपस्पृशो पानीयं पीत्वा मृष्टं मणिप्रभम वृक्षशंडम उपव्रज स रामो रथमाविशत् अक्रूरहस्तौ उपामंत्रो निवेश्य च रथोपरि कालिंद्या रथम आगत्य स्नानं विधिवत् आचरत् निमज्ज तस्मिन् शरीरे जपन् ब्रह्म सनातनम् तौ एव ददृशे अक्रूरो रामकृष्णौ समन्वितौ तौ रथस्थौ कथम इहो सतौ आनकदुन्दुवे तर्हि शित्सानन्दे न स्त इति उन्मज्ज व्यचष्ट स तत्रापि च यथा पूर्वम् आसिनो पुनरेव स नमज्जदर्शनं जन्मे मृषा किं सलिले तयोः भूयस्तत्रापि स्वद्राक्षित् स्तूयमानं महेश्वरं सिद्धोचारणो गन्धर्वै
रसूरैर नतकंदरै सहस्र शिरसं देवं सहस्र फनमौलिनं नीलांबरं विशश्वेतं श्रृंगैर्श्वेतमिव स्थितं तत्सोत्संगे घनश्यामं पीतकौशेयवाससं पुरुषं चतुर्भुजं शांतं पद्मपत्रारुणेक्षणं चारु प्रसन्नवदनं चारुहासो निरीक्षणं शुभ्रुन्नसं चारुकर्णं सुकोपलारुणाधरं प्रलम्बो पीवरभुजं तुङ्ग्यांशोरस्थलश्रियं प्रलम्बो पीवरभुजं तुङ्ग्यांशोरस्थलश्रियं कुम्भकण्ठं निम्ननाभिं बलिमत् पल्लवोदरं प्रलम्बो पीवरभुजं तुङ्ग्यांशोरस्थलश्रियं कुम्भुजं निम्ननाभिं बलिमत् पल्लवोदरं बृहद् कटितटश्रोणी करोभौरुद्वयान्वितं चारुजानुयुगं चारुजङ्घ्यायुगलो संयुतं तुङ्गोगुलोफ्यारुणनखो ब्रातो दीधीतिभिर्वृतं तुङ्गोगुलोफ्यारुणनखो ब्रातो दीधीतिभिर्वृतं नवाङ्गुलीयङ्गुष्ठोदलैर्विलसत् पादुपङ्कजं सुमहार्हो मणिभ्रातो किरीटो कटकाङ्गदै कटिशूत्रो ब्रह्मसूत्रो हारो नुपुरकुण्डलै भ्राजमानं पद्मकरं शङ्खचक्रो गदाधरं श्रीवत्सवक्षसं भ्राजत्कौस्तुभं वनमालिनं सुनन्दनन्दप्रमुखैः पार्षदैः सनकादिभिः सुरेश्वैर्ब्रह्मरुद्राद्वैर्नवभिश्च द्विजोत्तमैः प्रह्लादनारदवसुप्रमुखैर्भगवतोत्तमैः स्तूयमानं पृथग्भावैर्वचोभिरमलात्मभिः श्रिया पुष्टा गिराकान्ता कीर्तातुष्टिलयोर्जया श्रिया पुष्टा गिराकान्ता कीर्तातुष्टिलयोर्जया विद्यया सक्ता मायया च निषेवितं विलक्ष्यो सुभृशं प्रीतो भक्त्या परमया युतः हृष्यत्वनूरुहो भावो परिक्लिन्नात्मलोचनः गीरागदगदयास्तौषित् सत्त्वम् आलम्ब सत्ततः प्रणम्य मुर्दावहितः कृताञ्जलिपुटः सनै इति श्रीमद्भागवत महापुराण परमहंससंहितायां वैयासिकां परमहंससंहितायां वैयासिकां दशमस्कन्धे श्रीमदक्रूर प्रतिजानं नाम एकोनचत्वारिंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंससंहितायां वैयासिकां दशमस्कन्धे चत्वारिंशोऽध्यायः प्रारम्भः श्रीक्रूरवाच नतोऽस्मि अहं त्वखिल हेतु हेतुं नारायणं पुरुषमाद्यमव्ययं जन्नाभिजातादरविन्दकोशाद् ब्रह्माविरासीद् यतो एषो लोकः भूस्तोयोमग्निपवनः क्षम् आदिर्महानजादिर्मनो इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे जे हेतवस्ते यगतो अंगो भूतः नैते स्वरूपं विदुरात्मनस्ते हि अजादयो
अनात्मोत्तया गृहीता अजो अनुबद्धो स गुणैरजाया गुणात् परम वेद नौते स्वरूपम त्वां योगिनां जयन्ति अध्या महापुरुषमीश्वरम साध्यात्मं साधिभूतञ्च साधिद्वैवञ्च साधवः त्वां योगिनो यजन्ति अध्या महापुरुषमीश्वरम् साध्यात्मं साधिभूतञ्च साधिद्वैवञ्च साधवः तर्या च विद्या केचित् त्वं वै वैतानिकादिजः तर्या च विद्या केचित्त्वं वै वैतानिकादिजः जजन्ति वीततोर्जज्ञैर्नानारूपामराक्षया तर्या च विद्या केचित्त्वं वै वैतानिकादिजः जजन्ति वीततोर्जज्ञैर्नानारूपामराक्षया एके त्वाखील कर्मणि एके त्वाखील कर्माणि सन्यासो परमं गतः ज्ञानीनो ज्ञानयोग्येन जजन्ति ज्ञानविग्रहं अन्ये च संस्कृतात्मनो विधिना अभिहितेन ते जजन्ति त्वं मायास्त्वं वै बहुमूर्तेकमूर्तिकम् अन्ये च संस्कृतात्मनो विधिना अभिहितेन ते जजन्ति तन्मयास्त्वं वै बहुमूर्तेकमूर्तिकम् त्वम् एव अन्ये शिवोक्तेन मार्गेण शिवरूपिणं बहवाश्चार्यो विभेदेन भगवान् समुपासते सर्व एव जजन्ति त्वं सर्वो देव महेश्वरं ज्येऽपि अन्न देवता भक्त्या यद्यपि अन्न धियः प्रभो यथाद्री प्रभवा नद्यो पर्जन्या पुरीतः प्रभु विशन्ति सर्वतः सिन्धुं तद्वत्त्वं गतयो अन्ततः सत्यं रजस्तम इति भवतः प्रकृतिर्गुणः तेषु हि प्राकीतः प्रोता आब्रह्मस्तवरादयोः तुभ्यं नमस्ते तु अभिशक्तो दृष्ट्वै सर्वात्मनि सर्वधियाञ्च साक्षिणे गुणप्रवाहो अयम् अविद्यया कृतः प्रवर्तते देवो नीतिर्जगात्मसु अग्निर्मुखं ते अवनिरङ्घ्रीरीक्षणं सूर्यो नभो नाभिरथो दिशः श्रुतिः दौ कं सुरेन्द्रस्तव बाहुपोर्नवः कुक्षीर्मरुत्प्राणबलं प्रकल्पितं रोमाने वृक्षौषधयो शिरोरुहा मेघः परश्वास्थीनखानीते अद्रयुः रोमाने वृक्षौषधयो शिरोरुहा मेघः परशास्थीन नखानीते अद्रयोः निमेषनं रात्रि अहनि निमेषनं रात्रि अहनि प्रजापतिर्मेद्रस्तु वृष्टिस्तवो विरजमिष्वति तय्याभ्यात्मनो पुरुषे तयि तय्याभ्यायात्मनो पुरुषे तयि अभ्यायात्मनो पुरुषे प्रकल्पिता लोकः सपाला बहुजीवो संकुलः यथा जले संजिहते जलौकसो ओपी उदुम्बरी वा मसका मनोमयी जानी जानी हो रूपानि किरणार्थो विवर्षिः त्वयि रामृष्टसूचो लोका मुदा गायन्ति ते यशः
जानी जानी हो रूपानी किरणार्थम विवर्षि त्वयिरामृष्ट सूच लोका मुदा गायंती तेयस नमः करो नमस्वायो प्रलयाधि चराय च हय शीर्षे नमस्तुभ्यं मधुकैटो भो मृत्वे अकूपाय बृहते नमो मंदरो धारिणे क्षिति उद्धार विहाराय नमः सुकर मूर्तये नमस्ते अद्भुत सिंहायो साधु लोको भयापह वामनायो नमस्तुभ्यां क्रांतो त्रिभुवनाय च नमो भृगुणांपतये दीप्तखत्रवनच्छिदे नमस्ते रघुवर्यायो रावणांतकराय च नमस्ते वासुदेवायो नमः शंकरसनाय च प्रद्युन्नाय निरुद्धाय सततां पतये नमः नमो बुद्धाय शुद्धाय दैत्यदानवो मोहिने म्लेच्छप्राय खत्रो हन्ते नमस्ते कल्किरूपिणे भगवान् जीवलोको अयम् मोहितस्तव मायया अहम् ममेति असद्ग्राहो ब्रह्मते कर्मवत्मसु अहं चात्मा आत्मो जागारोदारार्थो सज्जनादिषु भ्रमामि स्वप्न कल्पेषु मुरुष सत्त्वधिया विभु अनित्वान आत्मो दुःखेषु अनित्वात् अनित्वान आत्मदुःखेषु अनित्वान आत्मदुःखेषु विपर्जय मतिर्हि अहम् दंदारामस्तमोविष्टो न जाने त्वात्मनः प्रियं यथा बुधो जलं हित्वा प्रतिच्छन्नं तदुद्भवै अभ्येतिमिगो तिष्णां वै तद्वत्त्वा अहं परानमुखः नोत्सहे अहं कृपणधि कामकर्म हतं मनः रद्धुम प्रमाथिभिश्चाक्षैर्ह्रियमानो मितस्ततः सो अहम् तवांघ्री उपोगतो अस्मि असतां दुरापम् तच्चापि अहम् भवदनुग्रह ईशमन्ने पुंसो भवेद्जर्हि संसारण्यपवर्गः स्तय्यब्जो नावो सदुपासनया मतिः स्वात् सो अहम् तवांघ्री उपगतो अस्मि असतां दुरापम् तच्चापि अहम् भवदनुग्रह ईशमन्ने पुंसो भवेद्जर्हि संसरण्यपोवर्गोः स्तय्यब्जो नावो सदुपासनया मतिः स्वात् नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे पुरुषो प्रधानाय ब्रह्मणे अनंतशक्तये नमस्ते वासुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभु इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां दशमस्कन्धे श्रीमदक्रूरस्तुतिनाम चत्वारिंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां दशमस्कन्धे एकोश्चत्वारिंशोऽध्यायः प्रारम्भः श्रीशुकुवाच स्तवतस्तस्य भगवान् दर्शयित्वा जले वपुः भूयः समाहरत् कृष्णो नटो नाट्यो मिवात्मनः सोऽपि चान्तर्हितं वीक्षो जलाद् उन्मज्जो सत्वरः कृत्वा चावस्वकं सर्वं विस्मितो रथमागमत् त्वम् अपृच्छद् ऋषिकेशः किं ते दृष्टो मिवाद्भुतं भूमौ वियति त्वयैव तथा त्वं लक्षयामहे श्रियक्रूर्वाच अद्भूतानि हो यावन्ति भूमौ वियति वा जले
तयि विश्वात्मके तानि किं मे अदृष्टं विपश्यतः यत्राद्भुतानि सर्वाणि भूमौ वियति वा जले त्वं त्वं अपश्यतो ब्रह्मन् किं मे दृष्टो मिहाद्भुतम् इत्युक्त्वा चोदयामासो स्वानन्द्यं गान्धिनी श्रुतः मथुराम् अनयद्रामं कृष्णं चैव दिनात्रये मार्गे ग्राम्यजना राजंस्तत्रो तत्रोपसंगतः वसुदेव सतौ वीक्षो प्रीत्वा दृष्टिं च चाददु तावद् ब्रजूक सहस्तत्रो नन्दो गोपादयो अग्रतः पुरोवमनम् आस्वाद्यो प्रतीक्षन्तो अवतस्थिरे तानो समेत्वा आहु भगवान् अक्रूरं जगदीश्वरः गृहीत्वा पाणिना पाणिं पश्रितं प्रहसन्निव भवानो प्रविशताम् अग्रे सहोयानः पुरीं गृहं वयं तु इहा अवमुच्चाथो ततो द्रक्षामहे पुरीं भवानो प्रविशताम् अग्रे सहोयानः पुरीं गृहं वयं तु इहा अवमुच्चाथो ततो द्रक्षामहे पुरीं से अक्रूरोवाच नाहं भवद्भ्यां रहितो प्रवेक्षे मथुरां प्रभु त्यक्तुं नार्हसि मां नाथो भक्तं ते भक्तवत्सल आगच्छो यामो गृहाणो आगच्छो यामो गृहाणो न स नाथानुकुर्वोधक्षज सहाग्रजः स गोपालैः सुहृद्भिश्च सुहृत्तम पुनीः पादरजसा गृहान् नो गृहो मेधिनां जच्छौचेन अनु तृप्यन्ति पितरो साग्नयो सुराः अवो निजाङ्घ्रिजुगलमासीत् शोको बलिर्महान् वैशर्यमतुलं लेभे गतिञ्चैकान्तीनान्तु या आपस्ते अंघ्रि बने जनी स्त्रीलोकानो सुचयो अपूनन आपस्ते अंघ्रि अवनजे अवने जन्न स्त्रीलोकानो सुचयो अपूयनन अपूयन शिर स्वा शिरसा धत्तो या सर्व स्वर याता सगरात्मजः देवदेव जगन्नाथ पुण्यश्रवणकीर्तनो यदुत्तमश्लोक उत्तमश्लोको नारायणो नमस्तुते देवदेव जगन्नाथ पुण्यश्रवणकीर्तनो यदुत्तमश्लोको नारायणो नमो अस्तुते श्री भगवान वाचो आयस्ये भवतो गृहम् अहम् आर्यो समन्वितः यदुश्चक्रो द्रुहं हत्वा वितोरिष्ये सुहृत् प्रियम् श्री सुकुवाचो एवम् उक्तो भगवता स क्रूरो विमना इव पुरीं प्रविष्टो कंसायो कर्माभिद्यो गृहं यजौ अथापरण्य भगवान् कृष्णः सङ्कर्षणान्वितः मथुरां प्रविशद गोपैर्दिदृक्षु परिवादितः ददर्शो तां स्फटिको तुंगो गोपुरो दारं बृहद् हेमकबाटतोरणां ताम्रारकुष्ठं परिखादूरा सदा मोद्यानरम्योपवनोपशोभितां सौवर्णो श्रृंगाटको हर्मो निष्कुटै श्रेणीसभाभिर्भवनैरुपस्कृतां वैदुर्यो वज्रामलो नीलविद्रुमैर्
Mukta Haridhir Balabhi Shubedishu Justesu Jala Mukarandho Kutrime Justesu Jala Mukarandho Kutrime Swavisto Parabatu Barhinaditam Sangsitto Ratyapanamargo Chattaram Sangsitto Ratyapanamargo Chattaram Pakirno Malyankuro Lajo Tondulam Apurno Kumbhair Dodhi Chandano Nokshitoi Prasuno Deepabali Vishapallavai Sabrindo Rambhyakramukai Saketuhi Salankritat Varo Griham Sapatri Kwai Tang Sam Pravisto Vasudevanandano Brito Vayasair Naradeva Matmana Drashtum Samiyustaritaha Purastriyo Harmani Chaiva Arurhur Nipot Utsuka Kachid Bipar Jagat Kaschid Bipar Jag Kaschid Bipar Jag Dhritovasto Bhushana Kaschid Bipar Jagat Dhritovasto Bhushana Bismito Chaikam Jugaleshu Athapara Kritoiko Patra Sabanoi Sabanoi Kanupura Kritoi kopatra sabanai konu pura Nantva dityastua parashchalo chanam Kaschid viparyagad dhrito vasto bhushana Bismesto bismitto chaikam jugaleshu athapara Kritoi kopatra sabanai konu pura Nantva dityastua parashchalo chanam Asnanta ekas tadapasho shotsava Abhajomana akrito upomajana Asnanta ekas tadapasho shotsava Abhajomana akrito upomajana Sapanto uttayo nishamyo nisvanam Propayantu arbho apayho matara Manangsi tasam aravindalochanaha Pragalabho lila hasitavalokanai Jaharamatto direndavikramo Drisham dadachiramanatmono utsavam Manansi tasam aravindalochanaha Pragalabha lila hasitavalokanai Jaga jaharamatto direnda vikramo Drisham dadat sri ramanatmano tsavam Drishtamuhu sruto manudruta cheto sastvam Tat prekshano smito sudhakshano labdhomana Anandamurtir mupagujo drishatma labdham Hishwatvacho juhur ananto marindamadhim Drishtamuhu srutamano druta cheta sahastam Tat prekshano smito sudhakshano labdhomana Anandamurtir mupagiyo drishatma labdham Hrishvatvacho juhur anantam arabindamadhim Prasad sikhararudaha Pratutphullo mukhambujaha Obho varshan shomanasvai Pramada baloke shabau Daddhakshatai shodapatrai Sraggandhaira bhupayanai Tau anarchu pramaditas tatro diyatayuho Uchuho paura ahu Gopohastapo kimacharan mahat Yahi
एतौ अनुपश्यन्ति नरलोक महोत्सवौ रजकं किञ्चिद् आयन्तं रजकं किञ्चिद् आयन्तं रङ्गकारं गदाग्रजः दृष्ट्वा जाचतो वासांसि धौतानि अत्युत्तमानि च देहि अवयो समुचिताङ्गं वासांसि चार्हतो भविष्यति परं श्रेयो दातुस्ते नात्र संशयो स याचितो भगवता परिपूर्णेन सर्वतः चाक्षेपं रुषतः प्राहो भृत्तो राज्ञो सुदूरमदः ईदृशानेव वासांसि नित्यं गिरीवने चरः परिधत्तो किमुद्वृत्त्वा राजो द्रव्यान्यभिप्सतो ईदृश्वानेव वासांसि नित्यं गिरीवने चरः परिधत्तो किमुद्वृत्त्वा राजो द्रव्याणि अभिप्सतो जातासु बालिशामैवं पार्थं यदि जिजीविषा बध्नन्ति घ्रन्ति लुप्यन्ति दीप्तं राजो कुलानि वै एवं विकथमानस्य प्रकुपितो देवकीसुतः रजकस्य कराग्रेण शिरः कायात् अपातयत् तस्यानुजीविनः सर्वे वासः कुशानो विसृज्य वै दुद्रुवुः सर्वतो मार्गं वासांसि जगृहे अच्युतः वशीतात्मप्रिये वस्त्रे कृष्णः शङ्करसनोस्तथा शेषान्य आदत्त गोपेभ्यो विसृज्यो भुवि कानिचित् ततस्तु बायकः प्रीतस्तयोर्वेषम् अकल्पयत् विचित्रो वर्णैश्चैलेयैराकल्पैरनुरूपतः नानालक्षणो वेषाभ्यां कृष्णरामो विरेयतुः सालङ्कृतौ बालगजौ पर्वनिवोषितेतरौ नानालक्षणो वेषाभ्यां कृष्णरामो विरेयतु सालङ्कृतौ बालगजौ पर्वनिवोषितेतरौ यस्य प्रसन्नो भगवान् प्रदात् सारूप्यम् आत्मनः श्रियञ्च परमां लोके बलैश्वर्यस्मृति इन्द्रियम् ततः सुदामनो भगवन् मालाकारस्य जगमतुः तौ दृष्ट्वा समुत्थायो ननाम शिरसा भुवि तयोरासनमानीय पाद्यञ्चाथार्हणादिभिः पूजांसानुगयश्चक्रे स्रक्तम्बूलानुलेपनै प्राहो न स्वार्थकं जन्म पावितञ्च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टा हि आगो मने वाम भवन्तो किल विश्वस्य जगतो कारणं परम् अवतीर्णौ इहांसेन क्षमाय च भवाय च न हि वाम विषमा दृष्टिः सुहृदोर्जगदात्मनो समयो सर्वभूतेषु भजन्तं भजतोरपि तौ आज्ञापयतं भृत्वं किमहं करवानि वां पुंसो अत्यानुग्रहो हि एष भवद्भिर्जन् निजुज्यते इति अभिप्रेतो राजेन्द्रो सुतमापृतो मन्मानसः षस्त्वै सुगन्धै कुसुमैर्मल्ला विरचिता ददौ इति अभिप्रेतो राजेन्द्रो सुतमापृतो मानसः षस्त्वै सुगन्धै कुसुमैर्मला विरचिता ददौ ताभिः
ताभिः ताभिः ईश्वरंकृतौ प्रीतौ कृष्णरामौ सहानुगौ प्रणोताय प्रपन्नाय ददतुर्वरदोवरान् सोऽपि ब्रवे अचलां भक्तिं सोऽपि ब्रवे अचलां भक्तिं तस्मिन्नेवाखिलात्मनि तद्भक्तेषु च सौहार्दं भूतेषु च दयां परम् इति तस्मै वरं दत्त्वा श्रियञ्चान्वयो वर्धिनीं बलं मायुर्यशो कान्तिं निर्जगामो सहाग्रजः इति श्रीमद्भागवते महाप्रभुसंहितायां वैया शिक्षां दशमस्कन्दे मथुरापुरोप्रवेश नाम एकोच्चत्वारिंशोऽध्यायः अथो श्रीमद्भागवते महाप्रभुसंहितायां वैया शिक्षां दशमस्कन्दे द्विचत्वारिंशोऽध्यायः प्रारम्भः शिशुक उवाच अथो व्रजन् राजपतेन माधवः स्त्रियं गृहीताङ्गविलेपभाजनं विलक्षकुबुजां जगतीं वराननं प्रपच्छजान्तीं प्रहसन् रसोप्रदः का त्वं वरोरवेतद्दुहानुलेपनं कस्याङ्गनेव कथयस्व साधुनः देही अवयोरङ्गो विलेपमुत्तमं श्रेयस्ततोस्तेन चिराद् भविष्यति श्रीशैरन्दिवाच दासी अस्मि अहं सुन्दरो कंसनमता तिवक्रो नामाहि अनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियं वीणाजुवं को अन्नतमस्तदर्हति रूपोपेशलमाधुर्जहसितालापवीक्षितै धर्षितात्मा ददौ सान्द्रम् उभयोरनुलेपनं ततःस्तौ अङ्गरागेण स्ववर्णेतरशोभिता सम्प्राप्तपरभागेन सुशुभाते अनुरञ्जितौ प्रसन्नभगवान् कुव्यां त्रिवक्रं रुचिराननं रज्जिं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलं पद्भ्याम् आक्रम्य प्रपदे द्व्यांगुली उत्तानुपानिना प्रगृज्य चिबुके अध्यात्मम् उदोनीनं मदोच्युतः सा तद्रज्जु समानांगी बृहच्छोणिपयोधरा मुकुन्दो स्पर्शनात् सद्दो बभूव प्रमोदोत्तमा ततो रूपो गुणौदार्ज सम्पन्न प्राहु केशवम् उत्तोरीयान्तमाकृष्यो स्मयन्ति यातो हृच्छया एहि वीरो गृहं जाम न त्वं त्यक्तुम् इहोत्सये एहि वीरो गृहं जाम न त्वं त्यक्तुम् इहो उत्सहे तयोन्मोथितोच्चित्ताय प्रसीदपुरुषर्षव एवं स्त्रिया जाच्छमानः कृष्णो रामस्य पश्यतः मुखं भिक्षानु गोपानं प्रहसंस्तमुवाचः एषामिते गृहं शुभ्रु पुंसाम् माधी विकर्षणम् एषामि ते गृहं शुभ्रु पुंसामाधी विकर्षणम् साधित्वार्थो अगृहानं न पन्थानं त्वं परायणं विसृज्यो माध्वा वन्यातं व्रजन् मार्गे वनिक्पथै नानोपायनो तम्बूलस्रग्गन्धै साग्रजोऽर्चितः तद्दर्शनो स्मरक्षोभाद् आत्मनं नावेदन् स्त्रियः विश्रस्तवासकवरो बलयालिक्षमूर्तयो ततः पौराणो पृच्छमानो धनुसहस्तानमच्युतः तस्मिन् प्रविष्टदृशे धनुर्वैन्द्रोमिवाद्भुतम्
ततः पौराणो पृच्छमानो धनुषः स्थानम् अच्युतः तस्मिन् प्रविष्टो ददृशे धनुरेन्द्रोऽमिवाद्भुतम् पुरुषैर्बहुभिर्गुप्तम् अर्चितं परमऋद्धिमत् वार्जमानो नृभिः कृष्णः प्रहस्यो धनुरादधि करेण वामेन सलीलम् उद्धृत्वं सज्जाञ्च कृत्वा निमिषेण पश्यतां नीनां विकृष्य प्रभोऽञ्ज मद्धतो जतेक्षुदन्दन् मदो कुर्युरुक्रमम् करेण वामेन सलीलम् मुद्रितं सज्जञ्च कृत्वा निमिषेण पश्यतां नृणां विकृष्य प्रभञ्जमद्धतो यथेक्षुदण्डं मदकरिरुक्रमः धनुषभज्यमानस्य शब्दः क्षं रोदसी दिशः पुरयामासोऽयं श्रुत्वा कंसः स्त्रासम् उपागमत् तद्रक्षिणः सानुचरं कुपिता आतुतायिनः गृहीतो कामा आवब्रूर्गृह्यतां बद्धतामिति अथो तानो दुरभिप्रायानो विलक्ष बलकेशवौ क्रुद्धौ धन्यनो आदायो सकले त्वांश्च जगन्तु बलञ्च कंसो प्रहितं हत्वा शालामुखात् ततः निष्क्रम्य चेरतु हृष्टौ निरीक्षो पुरसम्पदः तयोः तदद्भूतं वीर्यं निशम्यो पुरवासिनः तेयः प्रागलभ्यं रूपञ्च मेनुरे विबुदोत्तमौ तयोः तदद्भूतं वीर्यं निशम्य पुरवासिनः तेयः प्रागोलभ्यं रूपञ्च मेनिरे विबुदोत्तमौ तयोर्विरचतो स्वैरम् आदित्यो अस्तम् उपेयिबान् कृष्णनामौ भृतौ गोपयि पुराद् छकटमीयुतु गोपो मुकुन्दो विगमे विरहातुराया आशा सताशीशो हृता मधुपुर्यो भुवन सम्पश्यतां पुरुषभूषणो गात्रलक्ष्मीं हित्ते त्वरानो नु भजतश्चकमे अयनं श्री अवनीक्त्वाङ्घ्रीजुगलौ भुक्त्वा क्षीरोपसेचनम् उषतु स्त्वां सुखं रात्रिं गत्वा कंसो चिकीर्षितम् कंसस्तु धनुषो भङ्ग्यं रक्षिणां स्वबलस्य च बधं निशम्यो गोविन्दो रामो विकृतं परं दीर्घो प्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहूनि अचष्टो भयथा मृत्योर्दौत्तो कारणी च अदर्शनं सशिरसः प्रतिरूपे च सत्यपि असत्यपि द्वितीये च द्वैरूपं ज्योतिषां तथा छिद्रो प्रतितिच्छायायां प्राणघोषानुपश्रुतिः शर्णो प्रतीतिर्वृक्षेषु स्वपदानाम् अदर्शनं स्वप्ने प्रेतोपरिस्वाङ्गः खरजानं विषादनम् जयाद् नलोदमाल्लेकस्त्वैलाभ्यक्तो दिगम्बरः अन्यानि चेत्त्वम् अद्भुतानि स्वप्नो जागरितानि च पश्यन् मरणसन्त्रस्तो निद्रां लेभे न चिन्तया अन्यानि चेत्त्वम् भूतानि स्वप्नो जागरितानि च पश्यन् मरणसन्त्रस्तो निद्रां लेभे न चिन्तया बुष्टायां निशि कौरव सूर्ये चाभ्यो समुत्थिते करयामास वै कंसो मल्लक्रीडामहोत्सवं बुष्टायां निशि कौरव्यो सूर्ये चाभ्यो समुत्थिते करयामास वै कंसो मल्लक्रीडामहोत्सवं
आनर्चुः पुरुषारंग्यं तुर्जो भैर्यश्च जगनिरे मञ्चाश्चालङ्कृतः स्रग्भिः पतकाश्चैलो तोरणै तेषु पौरा जनो पदा ब्रह्म खत्रो पुरोगमः यथोपो योसं बिभिषु राजानश्चो कृतासनः तेषु पौरा जनपदा ब्रह्म खत्रो पुरोगमः यथोपो योसं बिभिषु राजानश्च कृतासनः कंसः परिवृतो आमत्वै राजमञ्चो उपाविशत् मण्डलेश्वर मध्यस्थो हृदयेन दूयता बाद्दो मानेषु तुर्येषु मल्लो तालोत्तरेषु च मल्लः सालङ्कृता दीप्ता सोपाध्यायः समाससत बाद्यमानेषु तुर्येषु मल्लो तालोत्तरेषु च मल्लः सालङ्कृता दृप्तः सोपाध्यायः समासत चानुरो मुष्टिकः कूटः सलस्थो सल एव च त आसीदुरुपस्थानं भल्गुबाद्योपहर्षितः नन्दो गोपादयो गोपा भोजो राजो समाहुतः निवेदितो पायो नास्ते एकस्मिन् मञ्चो आविशन् नन्दो गोपादयो गोपा भोजो राजो समाहुतः निवेदितो उपायनास्ते कस्मिन् मञ्चो आविशन् इति श्रीमद्भागवते महापुराणे ब्रह्मसूत्रो भाष्ये परमहंसं संहितायां वैयासिक्यां दशमस्कन्दे मल्लोरङ्गोपवर्णनं नामो द्विश्चत्वारिंशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंसं संहितायां वैयासिक्यां दशमस्कन्दे त्रिचत्वारिंशोऽध्यायः प्रारम्भः श्रीशुक उवाच अथो कृष्णश्च रामश्च कृतो शौचौ परन्तप मल्लोदुन्दुभिर्निर्घोषं श्रुत्या द्रष्टुम् उपेयतुः रङ्गद्वारं समासद्दो तस्मिन्नागम् अवस्थितम् अपश्यत्कुवलया पीरं कृष्णो अम्बष्टो प्रचोदितं बद्ध्वा परिकरं सौरिः समुज्यो कुटिलालोकान् उवाचो हस्तीपं वाचा मेघो नादो गभीरया अम्बष्टाम्बष्टो मार्गं नौ देही अपक्रमो माचिरं नो चेत् सकुञ्जरं त्वाद्द नयामि जमसाधनम् एवं निर्भोत्सितो अम्बष्टः कूपितः कूपीतं गजम् चतयामास कृष्णायो कालांतको यमुपमं करिन्द्रहस्तम् अभिद्रुत्व करेन तरसा गृहीत कराद् विगलितः सो अमं निहताङ्घ्रीषु अलीयत सक्रुद्धहस्तम् मचक्षानो घ्राणदृष्टिः स केशवं परामृशत् पुष्करेण स प्रहस्यो विनिर्गतः पुच्छे गृहीत्वा अतिबलं धनुषः पञ्चविंशतिं विचकर्षो यथा नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सब्बो दक्षिणतो अच्युतः बभ्रामो ब्रह्ममानेन गोवत्सेनेव बालकः पुच्छे प्रगृह्यतातिबलं धनुषः पञ्चविंशतिं विचकर्षो यथा नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सब्बो दक्षिणतो अच्युतः बभ्रामो ब्रह्ममानेन गोवत्सेनेव बालकः ततो अभिमुखम् अभ्येत्त पाणिना हत्त वारणं प्राद्रवत् पतयामासो स्पृश्यमानः पदे पदे सधावन् क्रीडया भूमौ पतित्वा सहस उत्थितः
Shadhavan kridaya bhumo patitva sahasothita tvam matva patitam kruddho dantyabhyamso ahanat khitim shabikrami pratihati kunjarendro attamarshitaha shabikrami pratihati kunjarendro attamarshitaha Chuddhamano Mahamatrai Krishnam Abhodravat Rusha Tamapatantam Mashaddu Bhagavan Madhusudanaha Negriyo Panina Hastam Patayamasa Bhutale Patitasya Padakramo Mrigendro Ivalilaya Dantam Utpatrate Nevam Hasti Pangscha Ahanad Harihi Mritakam Deepam Utsrijo Dantopani Shama Vishat Angshon Nyasto Vishano Asrik Madabindu Virankitaha Biduro Sedo Konika Badanam Buruho Babu Brito Gopoi Kotipayir Balo Devo Janardano Rangyam Bibishatu Rajan Gajo Danto Bara Yudho Malyanam asanirninam naravarahastrinam smaromurtimanu gopanam sajjano ashatam khitibhujam sastasvapitaro sisuhu mittur bhajavater vidar vidusham tatyam param yoginam brishinam paradevateti viditurangyam gatoho sagrajah Hatam kovalaya pidam drishtva tau opi durjayo kangsho manasi opi kangsho manasi opi tada vrisham udbi jire nipo tau rejatu rangagatu mahabhujo vichitro veshabharanasagam varu yatha natto Uttama Vishudharinau Manaha Kshipanto Prabhaya Nirikshatam Nirikshyo Tau Uttama Purushau Jana Manchasthita Nagarau Arashtraka Nipo Nirikshyo Tau Uttama Purushau Jana Manchasthita Nagarau Arashtraka Nipo Paharsha Begat Kalite Kshana Nanaha Papurna tripta nayanais tadananam Pibanta eva chakshubhyam lihanta eva jivaya Jigranta eva nasabhyam Slishanta eva bahuvi Pibanta eva chakshubhyam lihanta eva jivaya Jigranta eva nasabhyam Slishanta eva bahuvi Uchuhu parasparam deva yatha drishtam Yatha srutam tadrupa gunam adhurjo pragalabhyo smarita ibo etau bhagavataho shakshad harir narayana sahi abotirnau viha angsena vasudeva sabesmani tau bhagavataho shakshad harir narayana sahi abotirnau viha angsena vasudeva sabesmani Eshavai kilo deva kyam jato nitascha gokulam kalo metam bason gudo babride nanda veshmani putana neno nitantam chakravatascha danavah arjuno gujhakah keshi dhanuko annecha tadvidha gavho sapala etena davagnehi parimochitah Kaliyodamitah swarpo indrascha vimadah kritah Shaptaho meko hastena dhito adri pravara amuna Varsho bata sanibhascha paritratancho gokulam Guppo asho nittam mudito hasito prekshanam mukham Pashanto vividhang stapangs Staranti smasramam muda Guppo asho nityam mudito hasito prekshanam mukham
पश्यन्तो विविधास्तापांस्तरन्ति स्माश्रमं मुदा वदन्ति आनेन वंशो अयम् जदह सुबहु विश्रुतः श्रियं जसो महत्वं च लप्स्यते परिरक्षितः अयं चाशाग्रजः श्रीमानो रामः कमललोचनः प्रलम्ब निहतो जेनो वत्सको जीवकादयोः जनेषु एवं ब्रुवानेषु तुर्येषु निनदत्सु च कृष्णरामौ समाभ्यस्य कृष्णरामौ समाभ्यस्य चानुरो वाक्यम् अवब्रीत् हे नन्दसून हे राम भवन्तो वीरसन्मतौ निर्युद्धो कुशलो श्रुत्वा राज्ञा हूतो दिदिक्षुणा हे नन्दसून हे राम भवन्तौ वीरसन्मतौ निजुद्धो कुशलौ श्रुत्वा राज्ञा हूतौ दिदिक्षुणा प्रियं राज्ञो प्रकुर्वत्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतम् अतो अन्यथा नित्यं प्रमुदिता गोपा वत्सपाला यथा स्फुटं वनेषु मल्लयुद्धेन क्रीडन्तश्चारयन्तिका तस्माद् राज्ञः प्रियं जूयं वयं च करवामहे भूतानि न प्रसीदन्ति सर्वभूतमयो नृपः तन्निशम्याब्रवीत्कृष्ण देशकालोचितं वचः निजुद्धमात्मनोऽभीष्टं मन्नमानो अभिनन्द च प्रजा भोजपतेरस्य वयं चापि वनेचरः करवाम प्रियं नित्यं तन्नः परमनुग्रह बाला वयं तुल्यो बलैः क्रीडिष्यामो यथोचितं भवेत् नियोध्यं मा अधर्म स्पृशेत् मल्लो सभासदः चानुरुवाच न बालो न किशोरस्तं बलश्च बलिनाम्बरः लीलायेभो हतो येन सहस्रोद्दीपशतभृत् चानुरुवाच न बालो न किशोरस्त्वं बलश्च बलिनाम्बरः लीलायेभो हतो येन सहस्रोद्दीपशतभृत् तस्माद्भवद्भ्यां बलिभिर्जोध्यव्यं नानयो अत्रो वै मयि विक्रमो वार्षेय बलेन सह मुष्टिकः तस्माद्भवद्भ्यां बलिभिर्जोद्धव्यं ना अनयो अत्र वै मयि विक्रमो वार्षेय बलेन सह मुष्टिकः इति श्रीमद्भागवते महाप्रभु परमहंस संहितायां वैयासिक्यां दशमस्कन्धे कुबलया पीडवधो नाम त्रिचत्वारिंशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महाप्रभु परमहंस संहितायां वैयासिक्यां दशमस्कन्धे चतुश्चत्वारिंशोऽध्यायः प्रारम्भ शिशुकुवाच एवं चर्चितो संकल्प भगवान् मधुसूदनः आशोषादथो चानुरं मुष्टिकं रोहिणी सुतः हस्ताभ्यां हस्तयोर्बध्या पद्भ्याम् एव चोपादयोः विचकर्षतुरन्य अन्यं प्रहस्यो विजिगीषया अरत्नेभ्यां जानुभ्यां चैव जानुनी शिरः सृष्णो रसोरस्तौ अन्य अन्यम् अभिजगमतु परिभ्रामणो विक्षेपो परिरभ्यावपातनै उत्सर्पणापसर्पणैश्चान्य अन्यं प्रत्यरुन्धताम् उत्थापनैरुन्नयनैश्च
चालनै स्थापनैरपि परस्परं जिगीषन्तु अपश्चक्रतुरात्मनः तद्बलाबलो वद्युध्यं समितः सर्वयोषितः उचुः परस्परं राजन् सानुकम्प्या बरूथशः महाअनयं बता धर्मो एषां राजो सभासदं जे बलाबलो वद्युध्यं राज्ञो अन्निच्छन्ति पश्यतु क वज्रो सारो सर्वांगौ मल्लौ शैलेन्द्रो सन्निभौ क चाति सुकुमारंगौ किशरो नाप्तो जौवनो धर्मो व्यतिक्रम हियस्सो समायस्सो ध्रुवं भवेत् यत्रा धर्मः समुत्तिष्ठेत् नास्तेयं तत्रोकर्हिचित् न सभां प्रविशेत् प्राज्ञः सभ्यो दशानुस्मरन् अब्रुवनो बिब्रुवन् अज्ञनरहो किल्विषमश्नुते न सभां प्रविशेत् प्राज्ञः सभ्यो दोषानुस्मरन् अब्रुवन् बिब्रुवन् अज्ञनरहो किल्विषमश्नुते बलगुतः शत्रु शत्रुमभितः कृष्णस्य वदनाम्भुजं बलगुतः शत्रुमभितः कृष्णस्य वदनाम्भुजं वीक्षतां समुबारी उक्तं पद्मकोशोमिवाम्बुभि किं न पश्यतो रामस्य मुखो मातामृलोचनं मुष्टिकं प्रति सामर्षं हाससंरभुशोभितम् पुण्यावतो व्रजभुवो जदयं नृलिङ्गगुरो पुराणपुरुषो वनचित्रमाल्ल पुण्यावतो व्रजभुवो जदयं नृलिङ्गगुरो पुराणपुरुषो वनचित्रमाल्ल गापालयन् सहवलः कनयंश्च वेणं विक्रीरयाञ्चति गिरित्रो रमार्चिताङ्घ्रि गोपोस्तपो किमचरन् जदमस्वरूपं लावन्नसारमसमर्दमनन्नसिद्धं दृग्भिः पिबन्ति अनुसवाभिनव समाभिनवं दुरापमेकान्तो धामजसः श्रियैश्वरस्य ऐश्वरस्य गोपोः स्तपोः किमचरन् जदमस्वरूपं लावन्नसारम् असमर्थमनन्नसिद्धं दृग्भिः पिबन्ति अनुसवाभिनवं दुरापम् एकान्तधामजसः श्रिय ईश्वरस्य जागोदहने अवहनने जागोदहने अवहनने मथनो लेप प्रेङ्खेङ्खानर्भोरुदितो क्षणो मार्जनादौ जागोदहने अवबहने जागोदहने अवोहनने जागोदहने अवहनने जागोदहने अवहनने मथनो लेपो प्रेङ्खाङ्खो नार्भोरुदितो क्षणमाज्जनादौ गायन्ति चैनं मनुरक्तधियो अश्रुकण्ठो धन्या भजस्त्रियो उरुक्रमो चित्तयानः प्रातोर्ब्रजाद् ब्रजतो आवीशतश्च सायं गोभिः समं कनयतो अस्सो निशम्मवेणुम् निर्गमोतूर्णम् अवलापति भूरि पुण्या पश्यन्ति सस्मितमुखं सदयावलोकम् जागोदहने अवहनने मथनो उपलेप प्रेङ्ख्यङ्खो नार्भोरुदितो क्षणो मार्जनादौ गायन्ति चैनम् अनुरक्तधियो श्रुकण्ठो धन्यावजस्त्रिय उरुक्रमो चित्तयानः
प्रातर ब्रजाद ब्रजतो आबिवेशतश्च सायं गोभिः समं कनयतो यस्य निशं निशं वेणुं निर्गम्य तूर्णमबलाः पथि भूरि पुण्यः पश्यन्ति स्वस्मितमुखं सदयावलोकम् एवं विभासमानासु स्त्रीषु योगेश्वरो हरिः शत्रुं हन्तुं मनश्चक्रे भगवान् भरतर्षभ सभया स्त्रीगिरः श्रुत्या पुत्रस्नेहो सुचातुरौ पितरो अन्नो तप्येतां पुत्रयोरबुबुद्ध्यौ बलम् सभया स्त्रीगिरः श्रुत्या पुत्रस्नेहो सुचातुरौ पितरो अन्नो तप्येतां पुत्रयोरबुद्ध्यौ बलम् तैस्तैर्निर्युद्धो विधिभिर्विविधैरुच्युते तरै तैस्तैर्निर्युद्धो विधिभिर्विविधैरुच्युते तैस्तैर्निर्युद्धो विधिभिर्विविधैरुच्युते तरै तैस्तैर्निजुद्धो विधिभिर्विविधैरुच्युते तरौ तैस्तैर्निजुद्धो विधिभिर्विविधैरुच्युते तरौ जुजुधाते यथान्यन्यं तथैव बलमुष्टिकौ तैस्तैर्निर्युद्धो विधिभिर्विविधैरुच्युते तरौ जुजुधाते यथा अन्यन्यं तथैव बलमुष्टिकौ भगवद्गात्रो निष्पातैर्वज्रो निष्पेष्टनिष्ठुरै चानुरो वज्रमानङ्गो मुहुर्ग्लानिम् अवापः भगवद्गात्रो निष्पातैर्वज्रो निष्पेषनिष्ठुरै चानुरो भज्यमानङ्गो मुहुर्ग्लानिम् अवापः भगवद्गात्रो निष्पातैर्वज्रो निष्पेषनिष्ठुरै चानुरो भज्यमानङ्गो मुहुर्ग्लानिम् अवापः सशेन वेग उत्पत्तो शासेन वेग उत्पत्तो मुष्टिकृतो करौ उभौ भगवन्तं वासुदेवं क्रुद्धो बक्षसि अबाधत शासेन वेग उत्पत्तो मुष्टिकृतो करौ उभौ भगवन्तं वासुदेवं क्रुद्धो बक्षसि अबाधत नाचलत् तत्प्रहारेण मालाहतो इपो इबो दीपः बाहोर्निगृज्य चानुरं बहुशो भ्रामयन् हरिः नाचलत् तत्प्रहारेण मालाहतो इबो दीपः बाहोर्निगृज्य चानुरं बहुशो भ्रामयन् हरिः नाचलत् तत्प्रहारेण मलाहतो इवो दीपः बाहोर्निगृज्यो चानुरं बहुशो भ्रामयन् हरिः भूपिष्ठे प्रथयामास तरसा क्षीणजीवितं विश्वस्ता कल्पकेशोस्रग्विन्दध्वजो इवापतत् भूपिष्ठे प्रथयामास तरसा क्षीणजीवितं विस्रस्ता कल्पकेशस्रग्वीन्द्रो ध्वजो इवापतत् तथैव मुष्टिकः पूर्वं समुष्टाभिहतेन वै बलभद्रेण बलिना तलेनाविहतो भृशं प्रवेपीतः सरुधीरं मुद्वमनु मुखतो अर्दितः व्यासो पपातोर् भूपतस्ते वाताहतो इवाङ्घ्रिपः प्रवेपितः स रुधिरमुद्वमनो
मुखतो ओर्दितः व्यासः प्रपातोर्बुपस्ते बाताहतो इवांघ्रिपः ततो कूटम् अनुप्राप्तं रामः प्रहरताम्बरः अवधित लीलया राजन् शावज्ञं वाममुष्ठिना तर्हि एव हि शलः कृष्णो पदापोहत शीर्षकः दीधा विशीर्णो स्तोषलको उभयो ओपि निपेततु चानुरे मुष्टिके कुटे शले स्तोषले हते शेषः पदोद्रवोर्मल्लः सर्वे प्राणपरीप्सवः गोपानो वयसान आकृष्य त्वयि संसृज्यो विजर्हतु बाद्यमानेषु तुर्येषु बलवन्तौरुतनु पुरौ जनः प्रजहिषु सर्वे कर्मणा रामकृष्णयोः रीते कंसं विप्रमुख्यः साधवः साधु साधु इति जनः प्रजहृष्यु सर्वे कर्मणा रामकृष्णयोः रीते कंसं विप्रमुख्यः साधवः साधु साधु इति हतेषु मल्लवर्जेषु विद्रुतेषु च भोजराटो नवारयत् स्वातुर्यानि वाक्यं चेदम् उवाचः हतेषु मल्लवर्षेषु विद्रुतेषु च भोजराट् नवारयत् स्वातुर्यानि वाक्यं चेदम् उवाचः निःसारयतो दुर्वित्तौ निःसारयतो दुर्वित्तौ वसुदेवात्मजौ पुरात् धनं हरतो गोपानं नन्द्यं बध्नीतो दुर्मतिं वसुदेवस्तु दुर्मेधा हन्यताम् आशु असत्तमः उग्रसेनः पिता चापि सानुगो परपक्षगः एवं विकथमाने वै कंसे प्रकुपितो अव्ययोः लघिम्नोत्पत्त्यो तर्षा मञ्चम् उत्तमं उत्तुङ्गमारुहत् इत्थं विकथमाने वै कंसे प्रकुपितो अव्ययोः लघिम्नोत्पत्त्यो तर्षा मञ्चम् मुत्तुङ्गो मारुहत् तमाभिषन्त्यम् आलोक्यो मृत्युमात्मनो आसनात् मनसि सहसोत्थाय जगृहे सो असि चर्मणि त्वं खर्गोपानिं विचरन्तमाशु सेनं यथा दक्षिणोऽस्वभ्यम्बरि त्वं खर्गोपानिं विचरन्तम् आशु सेनं यथा दक्षिणोऽस्वभ्यम् अम्बरि समग्रहित दुर्विषः उग्रतेया यथो उरगं तार्खोश्रुतः प्रसज्य प्रगृह्य केशेषु चलत्कीरीटिं प्रगृह्य केशेषु चलत्कीरीटं निपात्तो रङ्गोपरि तुङ्गमञ्चात् तस्योपरिष्टात् तस्योपरिष्टात् स्वयम् अब्जनावः पपातो विश्वाश्रयः आत्मतन्त्रः त्वं सम्परीतं विचकर्ष भूमौ हरिर्जथेभं जगतो विपश्यतः हा हेति शब्दः सुमहांस्तदाभूत् उदीरितः सर्वजनैर्नरेन्द्रो स नित्यो दुद्विग्नो धियातमीश्वरो पिबन् मदनो वा विचरन् स्वपन् शशन् स नित्योद्विग्नो धियातमीश्वरं पिबन् अदन् वा विचरन् स्वपन् शशन् ददर्शो चक्रायुधम् अग्रतो यतःस्तदेवरूपं दुरवापमाप स नित्योद्विग्नो धियातमीश्वरं पिबन् अदन् वा विचरन् स्वपन् शसन् ददर्श चक्रायुधम् अग्रतो यतःस्तदेवरूपं
दुरवापमापो तस्यानुजा भ्रातरो अष्टौ कंकन्यग्रोधो कादयुः अभ्युद्धवान् अभिक्रुद्धा भ्रातुर निर्वेशकारिणः तस्यानुजा भ्रातरो अष्टौ कंकन्यग्रोधो कादयुः अभ्युद्धवान् अभिक्रुद्धा भ्रातुर निर्वेशकारिणः तथातिरभसांस्तांस्तु संयत्यानुरोहिणीषतः अहनं परिघमुद्गम्य पशूनिवो मृगाधिपः ने दुर्दुन्दुभयो बम्नि ब्रह्मेशाद्या विभूतयोः पुष्पैकिरन्तस्त्वं प्रीतः शंससूर्नन्ऋतुस्त्रियः तेषां स्त्रियो महाराजो सुहृद्मरणदुःखितः तत्र अभियुयोर्निघ्नन्तो शीर्षानि अश्रुविलोचनः तेषां स्त्रियो महाराजो सुहृद्मरणदुःखितः तत्र अभियोर्निघ्नन्तो शीर्षानि अश्रुविलोचनः शयानानो वीरसर्यायां पतिन अलिंगो शोचति विलेपुः सुस्वरं नार्यो विसृजन्तो मुहुशुचः हा नाथ प्रियो धर्मज्ञो करुणानाथवत्सल तया हतेन निहता वयं ते सगृहो प्रयः तया विरहिता पत्न्या पुरियं पुरुषर्षभो न शोभते वयमिव निवृत्तो उत्सवमङ्गला अनागसां त्वां भूतानां कृतवान् द्रोहमूलवनं तेने मां भूदशां नीतो भूतधृक्को लभेत शम सर्वेषाम् इहो भूतानाम् एष हि प्रभवाप्पयो गुप्ता च तद् अवधायी न कश्चित् सुखो मेधते सर्वेषाम् इहो भूतानाम् एष हि प्रभवाप्पयो गुप्ता च तद् अवधायी न कश्चित् सुखो मेधते शिशुकुवाच राजो जोषितो आश्यास्यो शिशुकुवाचो राजो जोषितो आश्यास्यो भगवान् लोकभावनः जमाहुर्लौकिकीं संस्थां हतानां समोकारयत् शिशुकुवाचो राजो जोषितो आश्यास्यो भगवान् लोकभावनः जमाहुर्लौकिकीं संस्थां हतानां समोकारयत् मातरं पितरं चैव मोचयित्वाथो बन्धनात् कृष्णो रामो बबन्धाते शिरसा अस्पृश्यपादयो देवकी वसुदेवस्यो विज्ञायो जगदीश्वरो कृतो संबन्धनो पुत्रो सशज्जाते न शङ्कितौ देवकी वसुदेवस्य विज्ञाय जगदीश्वरौ कृतो संबन्धनौ पुत्रौ सशज्जाते न शङ्कितौ इति श्रीमद्भागवती महापुराणे परमहंससंहितायां वैयासिकां दशमस्कन्धे कंसवधो नाम चतुश्चत्वारिंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां दशमस्कन्धे पञ्चचत्वारिंशोऽध्यायः प्रारम्भः शिशुकुवाचो पितरो उपलब्धार्थो विदित्वा पुरुषोत्तमः मा भूदिति निजां मायां ततानो जगनमो जनमोहिनीं शिशुकुवाचो
पितरौ उपलब्धार्थौ विदित्वा पुरुषोत्तमः मा भूदिति निजामायं ततानो जनमोहिनीम् उवाचो पितरौ एतौ साग्रजः सततर्षव पश्रयावनतो प्राणन अम्बोताति सादरम नास्मत्तो नास्मत्तो जुवयस्तातो नित्योत्कंठी तयोरपि बालो पोगंडो कैशरः पुत्राभ्याम अभवान् कश्चित् न लब्धो दैवो हतयोर वासो नो भवदन्तिके जां बालः पितृगे हास्ता बिंदते लालिता मुदम सर्वार्थो संभवो देहो सर्वार्थो संभवो देहो जनितो पोषितो यतो न तयोर याति निर्वेशम पित्रोर मर्तो शतायुषा सर्वार्थ संभवो देहो जनितो पोषितो यतः न तयोर याति निर्वेशम पित्रोर मर्तो शतायुषा यस्तयोर आत्मजोह कल्यो आत्मनान आत्मना च धनेन च यस्तयोर आत्मजोह कल्यो आत्मना च धनेन च वृत्तिम न दद्यात् तं प्रेतु स्वमांसं खादन्ति यस्तयो रात्मजः कल्यो आत्मा आत्मना च धनेन च वृत्तिं न दद्यात् तं प्रेतु स्वमांसं खादन्ति मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नञ्च कल्लो कल्लो अभ्रिव्रच्छशनो मृतः मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नञ्च कल्लो अभिव्रच्छशनो मृतः तन्यावो कल्लयो तन्यावो कल्लयो तन्यावकल्ययो कंक्षात् नित्यं मुद्विग्न चेतसो मेघो मेते व्यतिक्रांता दिवसा वामनो अर्चतो तत्क्षन्तुम् अर्हतो स्तातु मातोर्नौ परतन्त्रयोः अकूर्वतोर्वाम शुश्रूषां क्लिष्टयोर्दुर्हृदाभृशं तत्क्षन्तुम् अर्हतो स्तातु मातोर्नौ परतन्त्रयोः अकूर्वतोर्वाम शुश्रूषां क्लिष्टयोर्दुर्हृदाभृशं शिशुकुवाचो इति शिशुकुवाचो इति मया मानसस्यो हरेर्विश्वात्मनो गिरा शिशुकुवाचो इति माया मनुष्यो हरेर्विश्वात्मनो गिरा मोहितौ मोहितौ अंकौ मारोपो परिसज्जापतुर्मुदम शिशुकुवाचो इति माया मनुष्यो हरेर्विश्वात्मनो गिरा मोहितौ अंको अंकमारोपो परिसज्जापतुर्मुदम सिंचन्तौ अश्रुधाराभिः स्नेहोपासेन चावृतौ न किञ्चित् उचतो राजन् बाष्पकण्ठौ विमोहितौ एवम् आश्यस्यो पितरो भगवान् देवकीशतः माता महन्तु उग्रसेनं जदुनाम् अकरत् निपम् आहो चास्मान् महाराजो प्रजाश्चाज्ञप्तुमर्हसि जजाति शापाद् जदुभिर्नाशितव्यं निपासने आहो चास्मान् महाराजो प्रजाश्चाज्ञप्तुमर्हसि जजाति शापाद् जदुभिर्नाशितव्यं निपासने
एवं आश्यास्यो पितरो भगवान् देवकी सुतः माता महान्तु उग्रसेनं जदुनाम अकरत् निपम। आहो चास्मान महाराजो प्रजाश्चाग्गप्तुमर्हसि जजाति शापात् जदुहिर्नाशितव्यं निपासने मयि भृत्तो उपासीते भवतो विबुधादयो बलिं हरन्ति अवनतः किमुतान्ने नराधिपः सर्वानुसानो ज्ञातिसम्बधानो दिग्भो कंसो भयाकुलानो जदुवृषि अन्धकं मधुदशार्हो कुकुरादिकानो सर्वाणो शानो ज्ञातिसम्बधानो दिग्भो कंसो भयाकुलानो जदुवृषि अन्धकं मधुदशार्हो कुकुरादिकानो सभाजितानो समानयो सभाजितानो समानज्यो विदेशा वासो कर्षितानो नवासयत् स्वगृहेषु वृत्वै सन्तर्पविश्वकृत् कृष्णो संकर्षनो भुजैर्गुप्तालब्धमनोरथः कृष्णो संकर्षनो भुजैर्गुप्तालब्धमनोरथः गृहेषु रेमिरे सिद्धः कृष्णरामो गतो जरः कृष्णो संकर्षनो भुजैर्गुप्तालब्धमनोरथः गृहेषु रेमिरे सिद्धः कृष्णरामो गतो जरः वीक्षन्तो अहोरहो पीता मुकुन्दवदनां भुजं नित्यं प्रमुदितं श्रीमत् सदयस्मितो वीक्षणम् तत्रो प्रवयसो ओपि आसनो जुबानो अति बलौयसः तत्रो प्रवयसो ओपि आसनो जुबानो अति बलौयसः पिबन्त अक्षयैर्मुकुन्दस्य मुखाम्बुजो सुधामुः अथो नन्द्यं समासाद्य भगवान् देवकीशतः शङ्कर्षणश्च राजेन्द्र परिषज्येदम् अमोचतु अथो नन्दं समासाद्य भगवान् देवकीशतः शङ्कर्षणश्च राजेन्द्र परिषज्येदम् अमोचतु पितरी पितर्युवाभ्यां स्निग्धाभ्यां पोषितौ ललितौ भृशं पितरोऽभ्योधिका प्रीतिरात्मज्येष्वात्मनो अपि पितरी युवाभ्यां स्निग्धाभ्यां पोषितौ ललितौ भृशं पितरोऽभ्योधिका प्रीतिरात्मजेषु आत्मनो अपि स पिता सा च जननी जौ पुष्णितां सपुत्रवत् शिशून बन्धुभिरुत्सृष्टान् कल्लै पोषो रक्षणे यातो जुवां व्रजं तातो वयं च स्नेहदुःखितान् ज्ञातिनो वो द्रष्टुमेष्यामो विधाय सुहृदां सुखम् एवं शान्तयो भगवान्नन्द्यं स व्रजमच्युतः वासो अलङ्कार अकुप्याद्वैरर्हयामासो सादरं इत्युक्तस्तौ परिषज्जनन्दः प्रणयो विह्वलः पुरायन् अश्रुभिर्नेत्रेशः गोपैर्व्रजं जजौ अथो सुरसुतो राजन् पुत्रयोः मकारयत् पुरोधोषा ब्राह्मणस्य यथावत् द्विजो संस्कृतिं तेभ्यो अददात् दक्षिणा गावो रुक्ममालाः सालङ्कृताः सालङ्कृतेभ्यो सम्पूज्यो सवस्या क्षौममालिनी यः कृष्णो रामो जन्मार्खे मनोदत्या महामतिः
ताश्चाददाद अनुस्मृत्यो ताश्चाददाद अनुस्मृत्यो कंसेन अधर्मतो हृता ततश्च लब्ध संस्कारो द्विजत्वं प्राप्य सुब्रतो गर्गाद जदुकुलाचार्याद गायत्रं व्रतम अस्थितो प्रभवौ सर्वो विद्यानां प्रभवौ सर्वविद्यानां सर्वज्ञो जगदीश्वरो नान्यो सिद्ध्यामलं ज्ञानं गुहोमानो नरेतरै प्रभवौ सर्वविद्यानां सर्वज्ञो जगदीश्वरो नान्यो सिद्ध्यामलो ज्ञानं गुहोमानो नरेतरौ अथो गुरुकुले वासम इच्छन्तो उपोजगमतु अथो गुरुकुले वासम इच्छन्तो उपोजगमतु काश्यम संदीपनिम नामो हि अवन्ति पूर्ववासिनम यथोपसद्दतो दान्तो गुरुः वृत्तिम अनिन्दितम् ग्राह्यन्तो उपेतो स्म भक्ता विदोमिवादृतो यथोपाशद्दो तौ दान्तो गुरो वृत्तिम अनिन्दितम् ग्राह्यन्तो उपेतो स्म भक्ता देवोमिवादृतो यथोपाशद्दो तौ दान्तो गुरो वृत्तिम अनिन्दितम् ग्राहयन्तो बुपेतो स्म भक्त्या देवो मिवाद्रितो तयोर दीजो वरस्तुष्ट तयोर दीजो वरतुष्ट शुद्धो भावानुवृत्तिभिः प्रवाचो वेदान अखिलानो सांगोपनिषदो गुरुः सरहस्यं धनुर्वेदं धर्मानुनायो पथांस्तथा तथा चान्वीक्षिकिं विद्वां राजनीतिं च षड्विधां सर्वं नरवरो श्रेष्ठो सर्वो विद्यापवर्तको सकृत् निगदमात्रेण तौ संजगृहेतुर्निप सर्वं नरवरो श्रेष्ठो सर्वविद्या प्रवर्तको सकृत् निगदम् मात्रेण तौ संजगृहेतुर्निप अहो रात्रौ चतुःषष्ट्या संयत्तौ तौ अतिकलः गुरो दक्षिणयाचार्यं छन्दयामासतुर्निप द्वियः स्तयुस्तं महिमानं अद्भुतं संलक्षो राजन् अतिमानुषीं मतिं षण्मन्त्रो पत्न्या सौमहर्नवीमृतं बालं प्रभासे वरयं वरयां बभूवः तथेति अथारुज्यो मथा महारथौ तथेति अथा अरुज्यो महारथौ रथम् प्रभासम आशाद्दो दुरंत विक्रमो बेलाम उपब्रुज्यो निशीदतु क्षणम सिंदूर विदितारहनम आहरत्तयो तथेति अथा मारुज्यो महारथो रथम प्रभासम आशाद्दो दुरंत विक्रमो बेलाम उपब्रुज्यो निशीदतु क्षणम सिंदूर वदित्वार्हनुम् आहरत्तयुः तमाहु भगवान् आशु गुरुपुत्रः प्रदीयतां सो असो इहोत्तया ग्रस्तो बालको महतो उर्मिना से समुद्रवाचो नैवार्षो महं देवो दैत्यो पञ्चजनो महान् अंतर्जलोच्चर कृष्ण शंख रूप धरो असुर नैवा अहम अर्ह श्री समुद्रवाचो नैवा हर्षो महम श्री समुद्रवाचो नैवा हामर्षो महम देव दैत्यो पंचजनो महान
अन्तर्जलचरः कृष्णः शङ्खरूपधरो असुरः अस्ते तेनाहतो नूनं तच्छ्रुत्वा सत्वरं प्रभु जलमाविश्यो त्वं हत्वा नापश्यद् उदरे अर्वकम् तदङ्गो प्रभवं सङ्क्षमादायो रथमागमत् ततः संयमनीं नाम जमस्य दयितां पुरीं गत्वा जनार्दनः संख्यं प्रदद्मौ सहलायुधः गत्वा जनार्दनः शङ्खं प्रददमौ सहलायुधः शङ्खो निर्हादमाकर्ण प्रजा संयमनुयम तयोः सपर्यां महतीं चक्रे भक्ति उपबृंहिताम् उवाच अवनतः कृष्णं सर्वभूताशयालयं लीलामनुष्ययोर्विष्णो जुवयो करवाम किं श्री भगवान वाचु गुरुपुत्रम इह आनीतम निज कर्म निबंधनम आनयस्व महाराजो मच्छासनो पुरस्कृतः तथेति तेनो उपानीतम गुरुपुत्रम जदुत्तमो दत्वास्म गुरवे भूय वृणीष्वेति तमुचतु श्री गुरुवाच सम्यग् सम्पादितो वत्सो भवद्भ्यां गुरुनिष्क्रियः को नो जुष्मद्विधो गुरोः कामानं मा अवशिष्यते श्री गुरुवाच सम्यग् सम्पादितो वत्सो भवद्भ्यां गुरुनिष्क्रियः को नो जुष्मद्विधो गुरोः कामानं अवशिष्यते गच्छतम सगृहं वीरो कीर्तिर्वामस्तु पावनि छन्द्यांसि अजात जामिनी भवन्तु इहो परत्र च गुरुनैव अनुज्ञातो रथेन अनल अनिल रंहसा गुरुनैव अनुज्ञातो रथेन अनिल रंहसा आयतौ सपुरं तातो पज्जन्यो निनदेन वै समन्नदन् प्रजाः सर्वा दृष्ट्वा राम जनार्दनो अपश्यन्तो बहवहानि नष्टो लब्धो धना इव इति श्रीमद्भागवत महापरमहंससंहितायां वैयासिक्यां दशमस्कन्धे गुरुपुत्रानयनं नाम पञ्चाश्चत्वारिंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापरमहंससंहितायां वैयासिक्यां दशमस्कन्धे षठो चत्वारिंशोऽध्यायः प्रारम्भः शिशुकुवाचो ऋषीणां प्रवरो मन्ति कृष्णस्य दयितो सख शिष्यो बृहस्पतिः साक्षात् उद्धवो बुद्धिशतमः तमाहु भगवान् प्रेष्ठं भक्तमेकान्तीनं क्वचित् गृहीत्वा पाणिना पाणिं प्रपन्नार्ति हरो हरिः गच्छोद्भवो व्रजं सौम्य पित्र्योर्नौ प्रतिमाव गोपीनां मद्वियोगाद्धिं मत्सन्देशैर्विमोचय तामनमनस्का मत्प्राणामदर्थे त्यक्तदैहिका ममेव दयितं प्रेष्ठम् आत्मनं मनसा गतः जे त्यक्तो लोको धर्माश्च मदर्थितानो विवर्मि अहम् मयि त्वा प्रेयसां पृष्ठे दूरस्थे गोकुलस्त्रियः स्मरन्ति अङ्गो विमोह्यन्ति विरहोत्कण्ठव्यूहलः धारयन्ति अतिकृच्छेण प्रायः प्राणान् कथञ्चन प्रत्यागमनसन्देशैर्बल
वल्लभ्यो मे दैतात्मिकः धारयन्ति अतिकृच्छेन प्रायः प्राणान् कथञ्चन प्रत्यागमन सन्देशैर् वल्लभ्यो मे मदात्मिकः शिशुकुवाच इत्युक्तः उद्धवो राजन् सन्देशं भर्तुराद्रितः आदायो रथमारुह्य प्रजजो नन्दगोकुलं प्राप्तो नन्दव्रजन् श्रीमान् निम्लोचति विभावसौ छन्नजानः प्रविशतां पशूनां क्रूरेणवी बासितार्थे अभियुद्धद्भिर्नादितं शुम्भिभिर्विश्वैर्धावन्तीभिश्च वस्त्राभिरुधभारैशवस्सकान् बासितार्थे अभियुद्धद्भिर्नादितं शुष्मिभिर्भृष्वैर्धावन्तीभिश्च वस्त्राभिरुधभारैशवस्सकान् इतस्ततो विरङ्गद्भिर्गोवत्सैर्मण्डितं सितोय गोदोहो शब्दाभिरवं वेणूनां निशनेन च गायन्तीभिश्च कर्माणि शुभानि बलकृष्णयोः सालङ्कृताभिर्गोपिभिर्गोपैश्च सुविराजितम् अग्नि अर्कातिथि गो विप्रो पितृदेवार्चनान्वितै धूपो दीपस्य माल्यैश्च गोपावासैर्ममोरमम् अग्नि अर्कातिथि गो विप्रो पितृदेवार्चनान्वितै धूपो दीपस्य माल्यैश्च गोपावासैर्मनो ममोरमम् सर्वतः पुष्पितवनं द्विजालिकुलनादितं हंसकारण्डवाकीर्णैः पद्मषण्डैश्च मण्डितं तमागतं समाज्ञं कृष्णस्वानुचरं प्रियं नन्दः प्रीतः परिसज्य वासुदेव ध्यार्चयत् अर्चयत् भोजितं परमान्नेन संविष्टं कशिपौ सुखं गतश्रमं पर्यपृच्छत्पादौ संवहनादिभिः कश्चित् अङ्गो महाभागो सखान् सुरनन्दनः आस्ते कुशली अपत्वाद्वैर्युक्तो मुक्तो सुहृद् पितः कश्चिद् अङ्गो महाभागो सखान् सुरनन्दनः आस्ते कुशल्यपत्याद्वैर्युक्तो मुक्तो सुहृद् पितः दृष्ट्वा कंसो हतो पापो सानुगः सेन पाप्नना साधूनां धर्मशीलानां यदूनां दृष्टिया सदा अपि स्मरति न कृष्णो मातरं सुहृदः सखीन् गोपानो व्रजञ्चात्मनाथं गावो वृन्दावनं गिरिम् अपि स्मरति न कृष्णो मातरं सुहृदः सखीन् गोपानो व्रजञ्चात्मनाथं गावो वृन्दावनं गिरिम् उपायाय उपि आयस्वती उपायाश्वती गोविन्दः उपि आयस्वती गोविन्दः सज्जनानो सकृत् इक्षितुं तर्हि दक्षां तद्वक्तं सूनसं सुस्मिते क्षणं दावाग्निर्वातो वर्षाच्च वृषो सर्पाच्च रक्षितः दुरत्तैभ्यो मृत्युभ्यो कृष्णेन सुमहात्मना स्मरन्तां कृष्णबीर्याणि लीलापङ्गुः निरीक्षितं हसितं भाषितञ्चाङ्गुस्सर्वानः शिथिलाक्रियः सरित्शैलो वनोद्देशान्
शरीच्छैलो वनोद्देशानो मुकुंदो पदो भूषितानो आक्रीड़ान निक्षमानानाम मनोजाति तदात्मतां मन्ये कृष्णंचो रामंचो प्राप्तो इहो सुरेत्तमो सुरोत्तमो मन्ये कृष्णंचो रामंचो प्राप्तो इहो सुरोत्तमो सुरानाम महद अर्थायो गर्गस्य वचनम यथा कंसम नागायुत प्राणम मल्लौ गजपतिम तथा कंसम नागायुत प्राणम मल्लौ गजपतिम तथा अवधिष्ठाम लीलयैव पोषणीव मेगाधिपः तालत्रयम् महासारम धनुर्यष्टिमिवे भराट भवंजयिकेन हस्तेन सप्तामः सप्त्यामः अधादगिरिम् तालत्रयम् महासारम धनुर्यष्टिमिवे भराट भवंजयिकेन हस्तेन सप्तम महादधाद अधाद गिरिम प्रलंबो धेनुको अरिष्टो स्त्रिनावर्त बकातयो दैत्यः सुरासुर जितो हता जेने हलीलया शिशुकुवाचो इति संस्कृतो संस्कृतो नंदः कृष्णानुरक्तधि उत्तूत कंठो अभवत् तुषिं प्रेम पुषारुविह्वलः जशोदा वर्णमानानि पुत्रस्य चरितानि च श्रृणन्ति अश्रूणि अवाशाक्षित स्नेहोस्नुतो पयोधरा तयोरित्वं भगवती कृष्णे नन्दो जशोदयोः भिक्षानुरागं परमं नन्दमाहो उद्धवो मुदा श्री उद्धवाचो जुवं साग्तमो नूनं देहिनामीहो मानदो नारायणी अखिल गुरु जत कृता मतिरिदृशि एतो हि विश्वस्य च बीज जनौ राम मुकुंद पुरुषः प्रधानम् अन्यो भूतेषु विलक्षणस्य ज्ञानस्य चेशातो इमो पुराणौ जस्मिन् जनो प्राणवियोग काले खनम समाविश्य मनो विशुद्धं निरहित कर्माशय मासु जाति पराम गतिं ब्रह्म मयो अर्को वर्ण तस्मिन् भवन्तौ अखिलात्महेतौ नारायणे कारणो मर्तुमुट्टौ भावं विधत्तो नितरां महात्मनः किंवावशिष्टं जुवयो सुकृतं तस्मिन् भगवन्तौ अखिलात्महेतौ नारायणे कारणो मर्तुमुट्टौ भावं विधत्तो नितरां महात्मनः किंवावशिष्टं जुवयो सुकृतं आगमिष्यति अदीर्घेन कालेन वर्यम् अच्युतः प्रियं विधास्यते पित्रोर् भगवान् सत्त्वतां पतिः हत्वा कंसं रंगमध्ये प्रतीपं सर्वसत्त्वतां जदाहो समागत्य कृष्णः सत्यं करोति तत् मा खिद्यतं महाभागौ द्रक्षतो कृष्णमन्तिके अंतर्हृदि स भूतानाम आस्ते योति रिबोइधसि नहि अस्यास्ति प्रियः कश्चित् नाप्रियो अव्यास्तमानिनः नोत्तमो न अधमो वापि समानस्वाशमोऽपि वा न माता न पिता तस्यो न भार्या न सुतादयो नात्यो न परश्चापि न देहो जन्म एव च न च स्वकर्मो वा लोके सदसद मिश्रो जोनिषु
क्रीडार्थोऽशोऽपि साधूनां परित्राणाय कल्पते सत्यं रजस्तम इति भजते निर्गुणो गुणान् किरण अतीतो योऽपि किरण अतीतो ऽपि गुणैः सृजत्यवति हन्ति अज यथा भ्रमरिका दृष्टा यथा भ्रमरिका दृष्टा भ्रमतीव महीयते चित्ते कर्तरी तत्रात्मा कर्ते वाहं धियाश्रितः जुबयो यो रेव नैवायम आत्मजो भगवान हरि जुबयो रेव नैवायम आत्मजो भगवान हरि जुबयो रेव नैवायम आत्मजो भगवान हरि सर्वेषाम् आत्मजो हि आत्मा पिता माता स ईश्वर जुबयोरेव नैवायम् आत्मजो भगवान् हरिः सर्वेषाम् आत्मजो हि आत्मा पिता माता स ईश्वरः दृष्टं श्रुतं भूतो भावत् भविष्यत् स्थानुश्चरिष्णुर्महद् अल्पकञ्च दृष्टं श्रुतं भूतो भवत् भविष्यत् स्थानुश्चरिष्णुर्महदल्पकञ्च विना च्युताद् वस्तुतरां न वाच्यं स एव सर्वं परमाद्भूतः दृष्टं श्रुतं भूतो भवत् भविष्यत् स्थानुश्चरिष्णुर्महदल्पकञ्च विना च्युताद् वस्तुतरां न वाच्यं सैव सर्वं परमात्मभूतः एवं निशाशाब्रुवतोर्व्यातितो एवं निशाशाब्रुवतोर्व्यातिता एवं निशाशाब्रुवतोर्व्यातिता नन्दस्य कृष्णानुचरस्य राजन् गोपो समुत्थायो निरुपो दीपानो वास्तुनो समभर्चो दोधिन्यमन्थन एवं निशाशाब्रुवतोर्व्यातितानन्दस्य कृष्णानुचरस्य राजन् एवं निशाशाब्रुवतोर्व्यातितानन्दस्य कृष्णानुचरस्य राजन् गोपो समुत्थायो निरुपो दीपानो वस्तुनो समभर्चो दधिन्यमन्थनो ता दीपो दीप्तैर्मणिभिर्विरजुरज्जु विकर्षद्भुजकङ्कणस्रजः ता दीपो दीप्तैर्मणिभिर्विरजुरज्जुर्विकर्षद्भुजकङ्कणस्रजः चलत् नितम्बस्तनहारो कुण्डलत्तीशत् कोपोलारुण कुम्कुमाननः उद्गायतीनाम् अरविन्दलोचनं व्रजाङ्गनानां दिवस्पृशाद्धनिः दध्नश्च निर्मन्थनो शब्दो मिश्रितो निरश्यति जेनो दिशाम् अमङ्गलम् भगवति उदिते सूर्ये नन्दोद्दारिभजौकसः दृष्ट्वा रथं सातु कुम्भं कषायम् इति चाब्लुवन् अक्रूरो आगतो किंबा जकंसो सार्थो साधकः जेन नीतो मधुपुरीं कृष्णं कमललोचनः अक्रूरो आगतो किंबा य कृष्णस्वार्थो साधकः जेन नीतो मधुपुरीं कृष्णो कमललोचनः किं साधयिष्यति अस्माभिर्भर्तुः प्रीतस्य निष्कृतिं
ततो स्त्रीणां वदन्तीनां उद्धवो अगाध कृताहन्निकः इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिकचाम दशम स्कंदे उद्धवो जानो नाम षट्चत्वारिंशोऽध्यायः समाप्तः।